प्रणमामि महोदयः। नमः। प्रणमामि महोदय। सर्वेभ्यः प्रणामः। आरम्भं करोतु भो। आं महोदयः। दर्शनशास्त्रस्य अस्मिन् साङ्ख्यकारिकातत्त्वविवेचनवर्गे भवतां सर्वेषां संस्कृतानुरागिणां विद्वज्जनानां गुरूणां च स्वागतं। सर्वेभ्यश्च नमः। अस्य साङ्ख्यकारिकातत्त्वविवेचनवर्गस्य प्रारम्भे अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमन्तं रमेशकुमार महोदयं सादरं प्रार्थयामि। अयं महोदयः सम्प्रति सरला विरला विद्यालये रांच्यां संस्कृतशिक्षकरूपेण कार्यं कुर्वन् अस्ति। पुनश्च संस्कृतभारत्याम् अयं महोदयः रांचीजनपदसंयोजकः अपि अस्ति। इदानीम् अहं मङ्गलाचरणार्थं महोदयं सादरं निवेदयामि। श्रीमान् रमेशकुमार महोदयः। धन्यवाद पप्पू महोदय, मह्यम् अवसरं दत्तवान्, धन्यवाद। चन्द्रकान्त शुक्ल महोदय प्रणमामि अहम्। प्रणामः। यं ब्रह्मा वरुणेन्द्ररुद्र मरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः, देवाय तस्मै नमः, देवाय तस्मै नमः। धन्यवाद पप्पू महोदय। आं धन्यवादः महोदयः। इदानीम् अस्य वर्गस्य प्रारम्भे मङ्गलाचरणानन्तरम् अहम् अद्यतनव्याख्यानस्य कृते आचार्यान् महोदयान् सादरं प्रार्थयामि। श्रीमन्तः महोदयाः। धन्यवादः। सम्यक् रूपेण मङ्गलाचरणं कृतं रमेश महोदयेन। अस्तु। सम्प्रति व्यक्ततत्त्वानि यानि सन्ति
तेषां विषये विचारः प्रवर्तते। वस्तुतः एतानि तत्त्वानि केन केन प्रकारेण किं किं कार्यं कुर्वन्ति अस्य विवेचनं जायमानमस्ति। व्यक्ततत्त्वानि 23 सन्ति, महत्तत्त्वतः स्वीकृत्य पञ्चमहाभूतपर्यन्तं। तर्हि किञ्चित् पूर्वं जातमस्ति, अधुना अग्रे भवामः। कुत्र आसीत्? तर्हि एव अस्ति। अत्र स्वालक्षण्यं वृत्तिस्त्रयस्य शैषा भवत्य सामान्या सामान्यकरणवृत्तिः प्राणाद्याः वायवः पञ्च इति तु निश्चयेन जातमासीत्। अग्रे 30 कारिका अस्ति। युगपत् चतुष्टयस्य तु वृत्तिः क्रमशश्च तस्य निर्दिष्टा दृष्टे तथाप्यदृष्टे त्रयस्य तत्पूर्विका वृत्तिः। पूर्वं 29 कारिकायाम् अथवा 29 कारिकायां प्रतिपादितमस्ति यत् केन प्रकारेण अंतःकरणरूपेण त्रीणि तत्त्वानि यानि सन्ति, महत् अर्थात बुद्धि, अहंकारः, मनः च, तानि केन प्रकारेण कार्यं कुर्वन्ति। अधुना अग्रे तस्यैव विवेचनमस्ति। अत्र युगपत् चतुष्टयस्य तु वृत्तिः क्रमशश्च तस्य निर्दिष्टा। अत्र चतुष्टयस्य निरूपणमस्ति। चतुष्टयस्य अर्थात् त्रीणि तत्त्वानि तु पूर्वं जातानि एव सन्ति। चतुर्थ तत्त्वरूपेण सर्वाणि इन्द्रियाणि, अर्थात इन्द्रियाणि मनः, बुद्धिः, अहंकारश्च। तर्हि युगपत् चतुष्टयस्य वृत्तिः क्रमशश्च तस्य निर्दिष्टा, अर्थात युगपत् चत्वारोपि युगपत् भावेन, अर्थात एकीभूय मिलित्वा वृत्तिं व्यापारं वा कुर्वन्ति। पुनश्च क्रमशश्च तस्य निर्दिष्टा, क्रमशः तेषां निर्देशनं जायते। अग्रे अस्ति दृष्टे तथाप्य दृष्टे। दृष्टे अर्थात प्रत्यक्षे, अदृष्टे अर्थात प्रत्यक्षेतरे। प्रत्यक्षेतरे अर्थात परोक्षे, अर्थात अनुमानादिषु येषां विषयाणां विवेचनं भवति ते। तर्हि दृष्टे अर्थात प्रत्यक्षे, अदृष्टे अर्थात परोक्षे त्रयस्य तत्पूर्विका वृत्ति। त्रयस्य त्रयाणां त्रीणि तत्त्वानि यानि पूर्वम् उक्तानि सन्ति, तेषां तत्त्वानां तत्पूर्विका। पूर्वं यथा अस्ति, पूर्वं किं भवति? दृष्टं भवति। प्रत्यक्षेणैव यदा कस्यापि विषयस्य ज्ञानं जायते तदा एव तु तस्य अनुमानं भवति। अनुमाने इदं ध्यातव्यमस्ति यत् अनुमानं तस्यैव विषयस्य भवति यस्य प्रत्यक्षीकरणं जातमस्ति। अस्तु, यदि अस्माभिः प्रत्यक्षीकरणं न जातमस्ति तथापि वयं परार्थानुमानेन तस्य बोधं कुर्मः। परार्थानुमान विषये मया उक्तमस्ति यत् परार्थानुमाने प्रतिज्ञा हेतु उदाहरणम् उपनय निगमनं च इत्थं भवति। तर्हि एतानि
तत्त्वानि यदा भवन्ति तदा यद्यपि अस्माभिः अनुमानं न कृतमस्ति तथापि कोऽपि यः पूर्वम् अनुमानं कृतवान् अस्ति सः अस्मान् बोधयति अतः परन्तु अनुमानं प्रत्यक्षाश्रितमेव भवति प्रत्यक्षस्य यदा ज्ञानं भवति तदनन्तरमेव तस्य अनुमानमपि जायते तर्हि अत्र दृष्टे अदृष्टे अदृष्टे अर्थात परोक्षे इत्यस्य अभिप्रायः अदृष्टे अर्थात परोक्षे अर्थात अनुमानादिभिः यस्य ज्ञानं भवति तस्य एकवारं पुनः पश्यामः युगपत् चतुष्टयस्य तु वृत्तिः चतुष्टयस्य तु वृत्तिः युगपत् भवति अर्थात सम्मिल्य पुञ्जीभूय एतानि चत्वारि तत्त्वानि यानी इन्द्रियाणि मनः अहंकारः बुद्धिश्च सर्वाणि मिलित्वा कस्यापि विषयस्य ज्ञानं कुर्वन्ति तर्हि युगपत् चतुष्टयस्य तु वृत्तिः परन्तु अग्रे उक्तमस्ति क्रमशश्च तस्य निर्दिष्टः तस्य क्रमः अपि निर्धारितः अस्ति यद्यपि युगपत् रूपेण अथवा सम्भूय एतानि चत्वारि तत्त्वानि ज्ञानं कुर्वन्ति परन्तु तत्र क्रमशश्च तस्य निर्दिष्टः क्रमशः अपि तेषां कार्यं निर्दिष्टमस्ति केन प्रकारेण तर्हि अस्ति किं सर्वप्रथमम् इन्द्रियाणि आगच्छन्ति तदनन्तरं मनः आगच्छति तदनन्तरम् अहङ्कारः आगच्छति अन्ते बुद्धिः आगच्छति एषः एव क्रमः अस्ति बुद्धिः तु सर्वोपरि अस्ति महत्तत्त्वं तु सर्वोपरि अस्ति ततः स्थूलम् अस्ति अहङ्कारः ततोपि स्थूलम् अस्ति मनः मनसः अपि स्थूलम् सन्ति इन्द्रियाणि तर्हि कस्यापि विषयस्य यदि वयं प्रत्यक्षीकरणं कुर्मः तत्र किं भवति अस्माकम् इन्द्रियाणि पूर्वं तस्य प्रत्यक्षीकरणं कुर्वन्ति यदा इन्द्रियाणि प्रत्यक्षीकुर्वन्ति तदनन्तरं मनसः स्थानम् आगच्छति तदा मनः तस्मिन् विषये संकल्प विकल्पात्मकं करोति अनन्तरम् अहङ्कारः यः अस्ति सः अभिमानपूर्वकं तस्य विवेचनं करोति यत् इदं किं मया ग्राह्यमस्ति न वा ग्राह्यमस्ति अन्ते गत्वा बुद्धिः कथयति यत् अध्यवसायात्मिका बुद्धि निश्चयात्मिका वृत्ति बुद्धि भवति तदा निश्चयः जायते यत् इदं तत्त्वं मया ग्राह्यम् अथवा इदं तत्त्वं मया न ग्राह्यम् इत्थं सोपान रूपेण अत्र क्रमशश्च तस्य निर्दिष्टा इत्यस्य अभिप्रायः एषः अस्ति यत् सोपान रूपेण कस्यापि विषयस्य प्रत्यक्षीकरणं जायते यद्यपि युगपत् अस्ति चत्वारः मिलित्वा एव ज्ञानं कुर्वन्ति परन्तु तत्र युगपत् इति भावः यः अस्ति तत्रापि क्रमः निर्दिष्टः अस्ति क्रमः किमस्ति सर्वप्रथमम् इन्द्रियाणि कस्यापि विषयस्य ज्ञानं कुर्वन्ति तस्मिन् समये पूर्व सर्वप्रथमं निर्विकल्पकं ज्ञानं भवति यथा मया उक्तमेव आसीत् यत् नारदः यदा आगच्छति तस्मिन् समये निर्विकल्पकं ज्ञानं भवति तदनन्तरं सविकल्पकं ज्ञानं भवति
तथैव पूर्वम् इन्द्रियाणि कस्यापि विषयस्य प्रत्यक्षीकरणं यदा कुर्वन्ति तदा निर्विकल्पकं ज्ञानं यदा जायते तदनन्तरं सविकल्पक पक्षे शरणं भवति तदनन्तरं मनः आगच्छति तस्मिन् विषये संकल्पं करोति एतस्मिन् विषये मया इदमपि उक्तमासीत् संकल्प विकल्पात्मकं मनः भवति अतएव संकल्पं करोति विकल्पं वा करोति तदा अग्रे अहंकारः आगत्य अभिमानपूर्वकं तस्य निर्धारणं करोति यत् इदं मत्कृते उचितम् अस्ति न वास्ति वा अन्ते गत्वा निश्चयीकरणस्य कार्यमस्ति बुद्धेः तथा तस्य विषयस्य वयं ज्ञानं कुर्मः इति अत्र सांख्यदर्शने किञ्चित् विशिष्टतया अस्य तत्त्वस्य विवेचनं कृतमस्ति निश्चयेन अयं क्रमः अस्माकं मनसि भवत्येव कमपि विषयं यदि वयं पश्यामः तद्विषये इत्थमेव क्रमः जायते अस्यैव विवेचनं सांख्यदर्शने अस्यां कारिकायां कृतमस्ति पश्यामः युगपत् चतुष्टयस्य तु वृत्तिः युगपत् रूपेण चत्वारि तत्त्वानि व्यापारं कुर्वन्ति वृत्तिः अर्थात् व्यापारः क्रमशश्च तस्य निर्दिष्टा पुनश्च चतुर्णां मध्ये क्रमः अपि निर्दिष्टः अस्ति स्थूलतः शनैः सूक्ष्मतापर्यन्तं तर्हि सूक्ष्मतमं तत्त्वमस्ति बुद्धिः तर्हि बुद्धिः एव निश्चयं करोति अतएव अध्यवसायात्मिका बुद्धिः अस्ति दृष्टे तथाप्यदृष्टे त्रयस्य तत्पूर्विका वृत्तिः दृष्टे अर्थात प्रत्यक्ष द्वारा येषां विषयाणां ज्ञानं भवति तत्रापि पुनश्च परोक्षे अर्थात अनुमानादिभिः यस्य ज्ञानं भवति तत्रापि त्रयस्य अर्थात मनसः अहंकारस्य बुद्धेः च तत्पूर्विका वृत्तिः भवति तत्पूर्विका वृत्तिः अर्थात प्रत्यक्ष पूर्विका वृत्तिः भवति अर्थात मया उक्तमेव यत् प्रत्यक्षं तु अनुमानस्य कृते भवत्येव तर्हि प्रत्यक्षं पूर्विका वृत्तिः अस्ति प्रत्यक्ष द्वारा एव अनुमानस्य बोधः जायते अतएव तत्र त्रयः ये सन्ति ते प्रत्यक्ष पूर्वकं तं विषयं बोधयन्ति के एते त्रयः चत्वारः न चत्वारः तु दृष्टविषयस्य ज्ञाने सहायकाः भवन्ति परन्तु अदृष्टविषयस्य कृते अनुमानस्य कृते आभ्यन्तररूपेण यानि तत्त्वानि सन्ति तत्र मनः अपि आभ्यन्तरं भवति पुनश्च अहंकारः बुद्धिश्च तर्हि इत्थम् एते त्रयोपि व्यापारं कुर्वन्ति तस्य विषयस्य बोधं च कुर्वन्ति परन्तु तत्रापि इदं तत्त्वं निर्धारितमस्ति यत् तत्पूर्विका वृत्ति अर्थात परोक्षस्य ज्ञानार्थमपि पूर्वं प्रत्यक्षं यस्य जातमस्ति तस्य व्यापारस्य तत्र ज्ञानं भवेत् तदनन्तरं परोक्षस्यापि ज्ञानं जायते इति अनेन प्रकारेण अत्र यत् विवेचितमस्ति तत् अतीव महत्वपूर्णमस्ति पुनः एकवारं पश्यामः
युगपत् चतुष्टयस्य तु वृत्तिः इन्द्रियाणां मनसः अहङ्कारस्य बुद्धेश्च वृत्तिः व्यापारः युगपत् भवति मिलित्वा भवति अक्रमशश्च तस्य निर्दिष्टा पुनश्च तत्र क्रमः अपि निर्दिष्टः भवति पूर्वम् इन्द्रियै ततः मनसा पुनश्च अहङ्कारेण अन्ते गत्वा बुद्ध्या तस्य वयं ज्ञानं कुर्मः इति अग्रे उक्तमस्ति यत् दृष्टे तथा अपि अदृष्टे अंतःकरणं यदस्ति त्रीणि तत्त्वानि अंतःकरणरूपेण सन्ति तानि दृष्टपदार्थानां ज्ञानं कुर्वन्ति अदृष्टे अपि एतानि त्रीणि एव तत्र इन्द्रियं न तर्हि एतानि त्रीणि व्यापारं कुर्वन्ति सः व्यापारः अपि तत्पूर्विका वृत्तिः भवति तत्र वृत्तिः या भवति सा पूर्वतनीं वृत्तिम् आश्रित्य एव अग्रे वृत्तिः जायते अर्थात पूर्वतनीं वृत्तिम् अर्थात प्रत्यक्ष द्वारा यत् ज्ञानं प्राप्तमस्ति तस्य आवश्यकता भवति अदृष्टस्य ज्ञानार्थं भवतु अग्रे भवामः अग्रे अस्ति स्वां स्वां प्रतिपद्यन्ते परस्पराकूत हेतुकां वृत्तिं पुरुषार्थ एव हेतुर्न केनचित् कार्यते कारणम् स्वां स्वां प्रतिपद्यन्ते परस्पराकूत हेतुकां वृत्तिं स्वां स्वां प्रतिपद्यन्ते स्व विषयानुरूपम् एतानि तत्त्वानि कस्यापि तत्त्वस्य ज्ञानं कुर्वन्ति एतानि प्रतिपद्यन्ते यानी प्राप्यन्ते केन प्रकारेण परस्पराकूत हेतुकां वृत्तिं परस्पर आकूत हेतुकां आकूति ज्ञानम् अभिप्रायस्य ज्ञानम् आकूति अर्थात सामान्यं ज्ञानं भवति तथैव इदम् अत्र अस्ति अतएव अस्य ज्ञानं किं तस्य अभिप्रायस्य ज्ञानार्थं वृत्तिम् आगच्छति माने व्यापारः आगच्छति अग्रे पुनः उक्तमस्ति पुरुषार्थ एव हेतुर्न केनचित् कार्यते कारणम् तत्र पुरुषार्थ एव हेतु पुरुषार्थ अर्थात सामान्य रूपेण यथा पुरुषार्थस्य वयम् अर्थं कुर्मः धर्मार्थ काम मोक्षादिकं दिकस्य तस्य अभिप्रायः नास्ति सामान्य अभिप्रायः पुरुषार्थः माने पुरुषस्य यत् कार्यं भवति तत्र पुरुषार्थः एव हेतु पुरुषस्य यः प्रयत्नः अस्ति स एव कारणभूतः भवति पुरुषः एव तस्य विषयस्य ज्ञानं करोति न केनचित् कार्यते कारणम् अन्येन केनचित् कारणं न कार्यते कारणं माने सर्वोत्कृष्टं कारणं यत् भवति तत् न कार्यते अर्थात पुरुषः एव तस्य बोधं करोति पुनः एक बार पश्यामः स्वां स्वां प्रतिपद्यन्ते परस्पराकूत हेतुकां तादृशीं वृत्तिं यानि तत्त्वानि सन्ति तानि स्वयं स्वयमेव परस्परं मिलित्वा अभिप्रायस्य बोधनार्थं कार्यं कुर्वन्ति
कार्यं प्रतिपद्यन्ते, प्रतिपद्यन्ते अर्थात तु प्राप्यन्ते, अनेन प्रकारेण तस्य ज्ञानं जायते। अत्र पुरुषार्थः एव हेतु, पुरुषस्य यः प्रयत्नः भवति सः प्रयत्नः एव कारणभूतः भवति, न केनचित् कार्यते करणम्, अन्येन केनापि प्रकारेण कार्यं न क्रियते। अर्थात केवलं पुरुषस्य एव हेतुः तस्य बोधने समर्थः भवति। अतएव स्वां स्वां प्रतिपद्यन्ते परस्पर, यद्यपि एतानि त्रीणि तत्त्वानि यानि सन्ति स्वयं स्वयं सर्वेषां विषयाणां बोधने सक्षमाः भवन्ति, परन्तु पुरुषः एव तत्र ज्ञानार्थं हेतुभूतः भवति, अन्येन केनचित् करणरूपेण कार्यं न क्रियते। अस्तु, अत्र पुरुषस्य महत्त्वं प्रदर्शितमस्ति, यत् केन प्रकारेण पुरुषः, अत्र पुरुष इति शब्दस्य अभिप्रायः किम् आत्मा भविष्यति अथवा पुरुषः अर्थात् सामान्यः पुरुषः। अत्र तु सामान्यतया इत्थमेव प्रतीयते यत् पुरुषः अर्थात् सामान्यः जनः इति। जनः ये तस्य ज्ञानार्थं प्रवृत्ताः भवन्ति ते एव तेषां ज्ञाने समर्थाः भवन्ति, तेषां ज्ञानार्थं तेषां साहाय्यं कुर्वन्ति। एताः त्रीणि तत्त्वानि। भवतु, अग्रे भवामः। अग्रे अस्ति करणं त्रयोदशविधम्, तदाहरण धारण प्रकाशकरम्, कार्यं च तस्य दशधा हार्यं धार्यं प्रकाश्यं च। अत्र अस्ति करणं त्रयोदशविधम्। करणं सर्वोत्कृष्टं कारणं करणं साधकतमं करणम् इति रूपेण, अथवा करणम् इन्द्रियाणि। करणं त्रयोदशविधम् अर्थात कस्यापि विषयस्य ज्ञानार्थं यत् सर्वोत्कृष्टं कारणं भवति तत् करणं त्रयोदशविधं भवति। त्रयोदशविधानि तत्र किम् सन्ति? त्रीणि: बुद्धि, अहंकारः, मनः, दश इन्द्रियाणि, पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि। तर्हि अत्र त्रयोदशविधं यानी अर्थात एतानि त्रयोदश, एकादश इन्द्रियाणि, अहंकारः, बुद्धिश्च। तर्हि करणं त्रयोदशविधम् अर्थात एतै त्रयोदश करणैः कस्यापि विषयस्य ज्ञानं भवति। तत् ज्ञानं केन प्रकारेण भवति? तदाहरण धारण प्रकाशकरम्। तत्र किमस्ति? तत् आहरण धारण प्रकाशकरम् च। आहरणं स्वीकरणं, पुनश्च धारणं, तदनन्तरं च प्रकाशकरणं, पुनश्च कार्यं च तस्य दशधा, तस्य कार्यं च दश प्रकारकं भवति। आहार्यं धार्यं प्रकाश्यं च। तत् दशधा यत् कार्यं भवति तत् आहार्यं भवति, धार्यं भवति, पुनश्च प्रकाश्यं भवति। अत्र उपरि तन्पङ्क्तौ
अस्ति सः विषयः अस्ति तदाहरण धारण प्रकाशकरम्। अत्र धारणं नहीं, आहरणं धारणं प्रकाशकरं च अथवा प्रकाशं नहीं, प्रकाशकरम् एव, प्रकाशं कुर्वन्ति इति प्रकाशकरम्। तर्हि इत्थं त्रयः विषयाः एते भवन्ति। तत्र यानि कर्मेन्द्रियाणि भवन्ति तानि कर्मेन्द्रियाणि आहरण रूपेण, आहरणम् आहार्य, आहार्य इति शब्दस्य उल्लेखः आगच्छति तत्र अभिनये, आहार्याभिनयः, अथवा यस्य आहरणं क्रियते तथा धारणं क्रियते ते आहरण रूपेण भविष्यन्ति। तर्हि कर्मेन्द्रियाणि आहार्य रूपेण कार्यं कुर्वन्ति, ज्ञानेन्द्रियाणि तस्य विषयस्य प्रकाशनं कुर्वन्ति, अन्तःकरणैश्च तेषां विषयाणां धारणं भवति। यद्यपि तत्र पूर्वं तु आहरण प्रकाशकरं धारणम् इत्यादि रूपेण भवेत्, परन्तु अत्र क्रमः भिन्नः अस्ति। तथापि यदा वयम् अस्य अभिप्रायं कुर्मः तदा भविष्यति यत् आहरणम् इति कार्यं कर्मेन्द्रियाणां, प्रकाशकरम् इति कार्यं ज्ञानेन्द्रियाणां, पुनश्च धारणम् इति यत् कार्यमस्ति तत् कार्यमस्ति अन्तःकरणम्। अन्तःकरणानि त्रीणि, मनः अहङ्कारः बुद्धिश्च। इत्थं त्रयोदश तत्त्वानि आगत्य कस्यापि विषयस्य स्पष्टीकरणं कुर्वन्ति। तत्र किं किं भवति, के किं किं कार्यं कुर्वन्ति, तत्र अस्ति यत् कर्मेन्द्रियाणि आहरणं स्वीकरणं, वाक्पाणिपादपायु उपस्थादीनि एतानि कर्मेन्द्रियाणि कस्यापि तत्त्वस्य, यथा वाणी कस्यापि तत्त्वस्य आहरणं करोति। पुनश्च ज्ञानेन्द्रियाणि प्रकाशितानि कुर्वन्ति। ज्ञानेन्द्रियाणि ज्ञानस्य विषयाः सन्ति, ज्ञानस्य इन्द्रियाणि सन्ति। अतः एव ज्ञानस्य किं कार्यं भवति, कस्यापि विषयस्य प्रकाशनं तु ज्ञानम् अस्ति। अतः एव ज्ञानेन्द्रियाणि तेषां प्रकाशनं कुर्वन्ति। यानि कर्मेन्द्रियैः आह्रियन्ते तेषां विषयाणाम् आहरणं भवति, त एव विषयाः ज्ञानेन्द्रियैः प्रकाशितानि भवन्ति। अनन्तरम् अन्तःकरणैः एते विषयाः धार्याः भवन्ति। अर्थात् अन्तःकरणैः यदा अनुमतिः प्राप्यते तदा वयं तं विषयं स्वीकुर्मः। बहु सम्यक् रूपेण अत्र विवेचनमस्ति यत् केन प्रकारेण कमपि यदि विषयं वयं प्राप्नुमः तदा केन क्रमेण सः विषयः अस्माभिः ग्राह्यः न वा ग्राह्यः इति कथं भवति, एतदर्थमेव अस्ति यत् कारणं त्रयोदशविधं भवति। त्रयोदशविधं कारणं भवति। तत्र एतानि त्रयोदश भागत्रये विभक्तानि सन्ति। तत्र कर्मेन्द्रियाणि, ज्ञानेन्द्रियाणि,
ज्ञानेन्द्रियाणि प्राप्ति यत् इदं तत् इदं प्राप्ति यत् यत् क्षम्यतां महोदय, ध्वनिः सम्यक्तया न आयाति इदानीं। सम्प्रति श्रूयते? आं महोदय, श्रूयते इदानीं सम्यक्तया श्रूयते। मध्ये नेट् प्राब्लम् आगतमासीत्, अतः 3G मध्ये आगता। भवतु, परन्तु केन प्रकारेण किम् उक्तमस्ति, भवतु, व्यवधानं तु जातमेवस्ति। कथयामि पुनः एकवारं यत् अन्तःकरणं त्रिविधं नहीं, करणं त्रयोदशविधं, 32 कारिका अस्ति। करणं त्रयोदशविधं, तत्र करणं कारणमेव करणम् अथवा इन्द्रियं येन वयं बोधं कुर्मः, तत् करणं, तत् भवति त्रयोदशविधं। त्रयोदशविधं पञ्चकर्मेन्द्रियाणि, पञ्चज्ञानेन्द्रियाणि, त्रीणि च अन्तःकरणानि। तर्हि करणं त्रयोदशविधम्। तेषां त्रयोदशविधकरणानां त्रिधा विभागः जायते। तत्र कर्मेन्द्रियाणि आहरणं कुर्वन्ति कमपि विषयं यदा वयं ज्ञातुम् इच्छामः, यथा वाण्या किमपि तत्त्वं वयं गृह्णीमः, तदनन्तरं सः विषयः ज्ञानेन्द्रियैः बोध्यो भवति यत् तत् किमस्ति। तत्र प्रकाशताम् आयाति ज्ञानेन्द्रियैः। अनन्तरम् अन्तःकरणैः अस्य धारणं जायते। तदा वयं स्वीकुर्मः यत् इदं ग्राह्यम् अस्माभिः अस्ति, न वा ग्राह्यम् अस्ति, इत्थं धारणं भवति। तत्रापि क्रमः अस्ति। तत्र क्रमः पूर्वं मनः, तदनन्तरम् अहङ्कारः, तदनन्तरम् अन्ते बुद्धिः। तर्हि करणं त्रयोदशविधं, तदा हरण धारण प्रकाशकरम्। कार्यं च तस्य दशधा, आहार्यं धार्यं प्रकाश्यं च। तस्य कार्यं च दशधा, 10 प्रकारेण तस्य 33 अस्ति न। अन्तःकरणं त्रिविधं, दशधा बाह्यं त्रयस्य विषया, नहीं 33 एव तु। अन्तःकरणं त्रिविधं, 32 महोदय। अधुनापि 32 मध्ये स्मः, भवतु 32 एव भवतु। तर्हि करणं त्रयोदशविधं, तदा हरण धारण प्रकाशकरम्। अत्र अस्ति किम्, एकस्मिन्नेव पृष्ठे सर्वं दत्तमस्ति, अतएव मध्ये मध्ये विस्मरणं जायते यत् कः अंशः जातः, कः अंशः न जातः। तर्हि करणं त्रयोदशविधं, तदा हरण धारण प्रकाशकरं, कार्यं च तस्य दशधा, तस्य दशधा कार्यं च आहार्यं धार्यं प्रकाश्यं च। कार्यं च तस्य उपरि भविष्यति। करणं त्रयोदशविधं,
तदा हरण धारण प्रकाशकरम कार्यञ्च तर्हि आहरण धारण प्रकाशकरम तु कार्यमेव भविष्यति। पुनः तस्य दशधा आहार्यं धार्यं प्रकाशञ्च तस्य दश प्रकारकेण अर्थात अत्र उच्यते यत् शब्द स्पर्श रूप रस गंधा ये सन्ति ते दिव्य अदिव्य रूपेण भविष्यन्ति। केचन दिव्य रूपेण भविष्यन्ति केचन अदिव्य रूपेण भविष्यन्ति इति सांख्य दर्शनानुसारम् अस्ति। तर्हि दशधा अर्थात दिव्या दिव्य रूपेण एते शब्द स्पर्श रूप रस गंधा भविष्यन्ति तथा दशधा तेषां वृत्तिः भविष्यति। बाह्यं त्रयस्य विषयाख्यं त्रयस्य त्रीणि यानि तत्त्वानि सन्ति आभ्यंतर रूपेण अंतःकरण रूपेण तानि विषयाख्यं भवन्ति तस्य विषयस्य प्रतिपादनं ते कुर्वन्ति। मया पुनः इत्थं कृतं यत्र 33 कारिका मया पुनः पठिता भवतु 32 समाप्त। अधुना 33 कारिकायाम् आगच्छामः। उपरितः अधः अहम् आगतः आसम्। अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यं साम्प्रतकालं बाह्यं त्रिकालमाभ्यन्तरं करणम्। अत्र 33 कारिकायाम् अस्ति। किं पुनः 32 कारिका स्पष्टीकरणीया अस्ति किम्? न अभवत् महोदय, अभवत्। अधुना 33 कारिका अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यम्। अत्र किमस्ति यत् पंचकर्मेन्द्रियाणि पंचज्ञानेन्द्रियाणि एतानि बाह्य रूपेण सन्ति। आभ्यंतर रूपेण अंतःकरण रूपेण त्रीणि मनः अहंकारः बुद्धिश्च। तर्हि अंतःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यम्। पुनश्च त्रयः ये सन्ति तैः एव विषयस्य आख्यानं भवति विषयस्य ज्ञानं भवति। अन्ते गत्वा त्रिभिः अंतःकरणैः एव ज्ञानं जायते। यद्यपि ज्ञानेन्द्रियाणि अस्माकं भवन्ति एषा बहु स्पष्टः विषयः अस्ति यत् ज्ञानेन्द्रियाणि स्वं स्वं कार्यं कुर्वन्ति परन्तु तैः ज्ञानेन्द्रियैः यः विषयः प्राप्यते सः विषयः गृहीतः न भवति। वस्तुतः सः विषयः पुनः अंतःकरणैः गृहीतो भवति। सामान्यतया तु मनः एव गृह्णाति तदनन्तरम् एव तस्य ज्ञानं जायते। परन्तु सांख्यदर्शने उक्तमस्ति यत् न केवलं मनः एव न तत्र कारणं भवति अपि तु त्रीणि तत्त्वानि अर्थात् अहंकारः बुद्धिश्च एतानि अंतःकरणानि यानि सन्ति तानि मिलित्वा कस्यापि विषयस्य बोधं कुर्वन्ति। नेत्रयोः वयं कमपि विषयं पश्यामः भवतु परन्तु यद् विषयं यत् तत्त्वम् अस्माभिः दृष्टमस्ति तस्य तत्त्वस्य ज्ञानं तावत् न भविष्यति यावत् अंतःकरणानि तत्र स्वीकृतिं न दास्यन्ति। अतः अंतःकरणानाम् एव महत्त्वं तत्र विराजते। ज्ञानेन्द्रियाणि अथवा कर्मेन्द्रियाणि स्वं स्वं कार्यं कुर्वन्ति परन्तु अन्ततः अंतःकरणैः एव कस्या
कस्यापि विषयस्य पूर्णतया स्पष्टतया च ज्ञानं जायते। अतएव अत्र उक्तमस्ति अंतःकरणं त्रिविधम् दशधा बाह्यं तत्र बाह्यं दशधा अर्थात पंचकर्मेन्द्रिय पंचज्ञानेन्द्रिय अत्रयस्य विषयकम् त्रीणि यानि तत्त्वानि सन्ति तैः विषयस्य ज्ञानं जायते। साम्प्रतकालं बाह्यं त्रिकालम् आभ्यन्तरं करणम्। अत्र एकं विशिष्टं तत्त्वं प्रतिपादितमस्ति यत् साम्प्रतकालं बाह्यं बाह्यं यत् वस्तु भवति तत् साम्प्रतकालिकं भवति। साम्प्रतिके काले बाह्य इन्द्रियैः वयं कस्यापि विषयस्य ज्ञानं कुर्मः। बाह्य तत्त्वस्य ज्ञानार्थम् इन्द्रियाणि एव महत्वपूर्णानि सन्ति। यद्यपि तैः एव केवलं ज्ञानं न जायते, पूर्वं तु उक्तमेव अस्ति यत् बाह्येन्द्रियाणि यानि सन्ति तानि कस्यापि विषयस्य ज्ञानं कुर्वन्ति तदनन्तरं अंतःकरणे तस्य पूर्णतया बोधः जायते। परन्तु अत्र उक्तमस्ति यत् बाह्येन्द्रियैः साम्प्रतिकस्य विषयस्य केवलं ज्ञानं भवति, परन्तु अत्र अस्ति यत् साम्प्रतकालं बाह्यं त्रिकालम् आभ्यन्तरं करणं, परन्तु आभ्यन्तरं करणं यत् भवति तत् त्रिकालम् अस्ति। त्रिषु कालेषु तेन ज्ञानं जायते, अर्थात अंतःकरणैः यस्य ज्ञानं जायते तत् ज्ञानं न केवलं साम्प्रतिकस्य ज्ञानस्य कृते सन्ति अपितु अंतःकरणैः भूत भविष्यत् वर्तमानानामपि ज्ञानं भवितुम् अर्हति। अत्र एकः विषयः अस्ति विशिष्टः यत् भूतकालस्य तु ज्ञानं भविष्यति, वर्तमानकालस्यापि ज्ञानं भविष्यति, परन्तु भविष्यत्कालस्य कथं ज्ञानं भविष्यति। परन्तु अत्र यथा उक्तमस्ति सांख्यदर्शने सांख्यकारिकायां यत् त्रिकालस्य तत्त्वस्य ज्ञानार्थम् अंतःकरणानि भवन्ति। बाह्येन्द्रियाणि यानि सन्ति, यानि कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि, तानि किं कुर्वन्ति, तानि साम्प्रतिकस्य सम्प्रति यस्य विषयस्य वयं दर्शनादिकं कुर्मः तस्य ज्ञानं कुर्वन्ति। परन्तु अत्रापि इदं स्मरणीयमस्ति यत् बाह्यतत्त्वानामपि साम्प्रतिकतत्त्वानामपि ज्ञानार्थम् अंतःकरणानि तु भविष्यन्त्येव, परन्तु काले येषां ज्ञानं भवति तेषां तत्त्वानां ज्ञानार्थं बाह्येन्द्रियाणि उपयुक्तानि न भविष्यन्ति, परन्तु तेषां ज्ञानार्थम् अंतःकरणानि भविष्यन्ति। यथा वयं किमपि प्राचीनं विषयं स्मरामः तस्मिन् समये अस्माकं बाह्येन्द्रियाणि यानि सन्ति तानि तु निष्फलानि भवन्ति। तस्मिन् समये अस्माकं मनः एव स्मरणं करोति यत् इत्थं कदापि जातमासीत्। तदा तस्य ज्ञानं कथं भवति? अंतःकरणे। अतएव अंतःकरणानि यानि सन्ति त्रीणि तानि त्रिकाले कार्यं कुर्वन्ति। अब बाह्येन्द्रियाणि केवलं साम्प्रतिके समये एव कार्यं कुर्वन्ति। साम्प्रतिकस्य विषयस्यैव बोधने बाह्येन्द्रियाणि समर्थानि भवन्ति इति। इत्थं 33 कारिकायां किञ्चित् विशिष्टम् उक्तम्।
अस्ति। भवतु अद्य तावदेव भवेत्। यदि कोऽपि प्रश्नः स्यात् प्रणमामि आचार्य। भवद्भिः पूर्वम् उक्तं भविष्यत् विषये तो पूर्वमेव भवद्भिः अस्मान् बोधितवान्। यदा नद्यां जलम् आगच्छति तेन माध्यमेन ज्ञानं भवति, भविष्यस्य ज्ञानं भवति। नहीं तत्र भिन्नः विषयः अस्ति। तत्र तु अत्रापि तो यदा पिपीलिका स्वकीयम् अण्डान् नीत्वा यदा गच्छति तदा वृष्टिः अनुमानं भवति। तत्र अभ्यन्तर यदा त्रिकालाभ्यन्तर कारणं भवति भूत भविष्य वर्तमानस्तरैः तु ज्ञानं भविष्यति उदाहरणेन। तत्र एषा स्थितिः नास्ति। अस्माकं मनः अस्माकं बुद्धिः या अस्ति अथवा अस्माकम् अहङ्कारः यः अस्ति सः कथं भविष्यत् कालस्य विषयाणां ज्ञानं करिष्यति। तत्र अनुमानप्रकरणे सः विषयः निश्चयेन अस्ति यत् कारणं दृष्ट्वा कार्यस्य ज्ञानम् अथवा कार्यं दृष्ट्वा कारणस्य ज्ञानं भवति। अतः एव तत्रापि अस्ति यत् भविष्यत् काले इदं भविष्यति तस्य ज्ञानं तु भवति। तत्र अस्ति अनुमानप्रकरणे अस्ति। परन्तु अत्र किमस्ति? अत्र कथ्यते यत् अन्तःकरणं यत् अस्माकम् अस्ति, अन्तःकरणम् अर्थात् मनः एव केवलं चिन्तयतु। तर्हि मनः कथं भविष्यत् काले इदं किमपि भविष्यति अस्य ज्ञानं कथं करिष्यति? अत्र मम स्वयमेव साङ्ख्यदर्शने एषः प्रश्नः अस्ति। अस्य प्रतिपादनं भवतु टीकाकारैः कृतं स्यात् एव। सा गौडपाद भाष्य टीकायां लिखितं वर्तते एतद् विषयः। नदी पूर्व विशेष दर्शनात् अद्भुतायाः वृष्टेरनुमानं चित्तवृत्ति विशेषयो इति लिखितं वर्तते। तत्रापि तथैव अस्ति। परन्तु इदं तु अनुमते अस्ति। चित्तवृत्तयः अन्तःकरणानि किम् अनेन प्रकारेण अनुमानं करिष्यन्ति यत् अस्माकं जीवने किमपि इत्थं भविष्यति। सम्यक्। निश्चयेन टीकाकारः तु अस्माकं वैशिष्ट्यम् अस्ति। इदं अतीव प्रशंसनीयं तत्त्वमस्ति यत् अस्माकं ये व्याख्याकाराः भाष्यकाराः अभवन् ते यस्य ग्रन्थस्य भाष्यं लिखन्ति तत्प्रति कुत्रापि अनादरं तेषां मनसि न भवति। यद्यपि निश्चयेन ते इत्थं चिन्तयन्ति यत् एषः विषयः सम्यक् नैव प्रतिभाति, तथापि ते प्रयत्नं कुर्वन्ति यत् तस्य केनापि प्रकारेण बोधनं भवेत् इति। इत्थं सर्वेषु दर्शनेषु सर्वेषु शास्त्रेषु प्रायः एतादृशी एव स्थितिः अस्ति। पतञ्जलिः महाभाष्यस्य रचयिता अस्ति। सः कथयति यत् एषः पाणिनिः अस्ति यः सः यत् लिखितवान् अस्ति तत्र सन्देहावसरः अस्ति एव न। तथैव भाष्यस्य भाष्यानि पुनः भाष्येषु भाष्यं भाष्येषु भाष्यं भाष्येषु भाष्यम् अनेन प्रकारेण भाष्य परंपरा विराजते। तत्र यस्य ग्रन्थस्य अथवा यस्य भाष्यस्य भाष्यं प्राप्यते तत्र प्राक्तनस्य ग्रन्थकारस्य अथवा भाष्यकारस्य खण्डनं प्रायः न कृतमस्ति। अस्तु। आं महोदय, समीचीनं। परन्तु मम मनसि एषः प्रश्नः अस्ति, तस्य उत्तरम् अहं स्वयं न स्वीकर्तुं शक्नोमि।
भवतु अन्यः कोऽपि। नमो नमः महोदय, अहं पप्पु अस्मि। अत्र करणं त्रयोदशविधम् इति उक्तम् अस्ति। तत्र त्रयोदशेषु करणं त्रयमस्ति अन्तःकरणं, पुनः दशविधमस्ति बाह्यकरणमिति। तर्हि बाह्यकरणानि यानि सन्ति तैः यस्य कस्यापि विषयस्य ज्ञानं भवति तत्र तु कार्यव्यापारः तु अन्तःकरणे एव भवति। नहीं, एतानि दशविध कर्णानि यानि सन्ति, दशविध इन्द्रियाणि सन्ति, कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि च, तानि कमपि विषयं गृह्णन्ति, परन्तु गृहीत्वा प्रेषयन्ति मनः पार्श्वे। इत्थं तदा अन्तःकरणानि एव बोधयन्ति यत् एषः विषयः इदमस्ति। अतएव बाह्येन्द्रियाणि साक्षात् कस्यापि विषयस्य प्रतिपादने समर्था न भवन्ति यावत् पर्यन्तम् अन्तःकरणानि तस्य अनुमतिं न प्रयच्छन्ति। किम् इदमेव ज्ञातुमिच्छति? आम्, अभवत् महोदय। भवेत् तर्हि शान्तिपाठः यदि कस्यापि मनसि अन्या जिज्ञासा नास्ति तर्हि। आं महोदय, शान्तिमन्त्रं करोमि। कोऽपि प्रष्टुमिच्छति तर्हि? नास्ति, भवतु शान्तिपाठः। आं महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। प्रणमामि महोदय। स्वामिलामः। नमो नमः।